ಎಲ್ರಿಗೂ ನಮಸ್ಕಾರ. ಇದು ತುಂಬಾ ವಿಶೇಷ ಹಾಗೂ ಅಪರೂಪದ ಶುಕ್ರವಾರ. ನಾನು ಯಾಕೆ ಹೀಗೆ ಹೇಳಿದ್ದಂದ್ರೆ, ಇದು ಮೃಗಶಿರ ಮಾಸದ ಮೊದಲನೇ ಶುಕ್ರವಾರ. ಈ ದಿನದಂದು ಅನುರಾಧ ನಕ್ಷತ್ರವೂ ಬಂದಿದೆ. ಈ ದಿನ ನಾವು ಕುಬೇರ ದೇವರ ಒಂದು ಅತ್ಯಂತ ಶಕ್ತಿಶಾಲಿ ಮಂತ್ರವನ್ನು ಕೇಳುವ. ಈ ಮಂತ್ರವನ್ನು ಭಕ್ತಿಯಿಂದ ಇವತ್ತು 108 ಬಾರಿ ಕೇಳಿದ್ರೆ ವೈಭವದ ಜೀವನ ಪ್ರಾಪ್ತಿಯಾಗುತ್ತದೆ, ಅನಂತಾನಂತ ಸುಖ ದೊರೆಯುತ್ತದೆ, ದೇವೇಂದ್ರರ ರೀತಿ ಅಪಾರ ಧನ ಪ್ರಾಪ್ತಿಯಾಗುತ್ತದೆ ಮತ್ತು ಹಣ ಸಂಪಾದನೆಯ ಹೊಸ ದಾರಿಗಳು ಕಾಣಿಸುತ್ತವೆ. ಮುಖ್ಯವಾಗಿ ಈ ಮಂತ್ರವನ್ನು ಇವತ್ತು ಪೂರ್ತಿ 108 ಬಾರಿ ಶ್ರೀ ಕುಬೇರ ದೇವ್ರನ್ನು ಮತ್ತು ಶ್ರೀ ಲಕ್ಷ್ಮೀ ತಾಯಿಯನ್ನು ಸ್ಮರಿಸುತ್ತಾ ಕೇಳಿದ್ರೆ, ಕುಬೇರ ದೇವರು ಹಾಗೂ ಅಷ್ಟಲಕ್ಷ್ಮಿ ತಾಯಿಯರು ಸದಾ ನಮ್ಮ ಮನೆಯಲ್ಲೇ ನೆಲೆಸುತ್ತಾರೆ. ಇವತ್ತು ಬೆಳಿಗ್ಗೆ ಹಾಗೂ ಸಂಜೆ ಶ್ರೀ ತುಳಸಿ ತಾಯಿಗೆ ದೀಪವನ್ನು ಹಚ್ಚಿ. ನಿನ್ನೆ ನಾನು ಕೇಳಿದ ಪ್ರಶ್ನೆ, ಗುರು ರಾಘವೇಂದ್ರರ ಜನ್ಮ ನಕ್ಷತ್ರ ಯಾವುದು ಎಂದು. ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿ ಉತ್ತರ ಸಿ, ಮೃಗಶಿರ ನಕ್ಷತ್ರ. ಸರಿಯುತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರು ಶ್ರೀಕಂಠ ಮರಿಯಪ್ಪ. ಶ್ರೀಕಂಠ ಮರಿಯಪ್ಪ ಅವರೇ, ಭಕ್ತಿ ಮಾಡುವುದನ್ನು ಬಿಡ್ಬೇಡಿ ಅಂತ ಹೇಳ್ತಾ ಇವತ್ತಿನ ಪ್ರಶ್ನೆಯನ್ನು ನೋಡುವ. ಮೃಗಶಿರದಲ್ಲಿ ಮೃಗ ಅಂದರೆ ಯಾವ ಪ್ರಾಣಿ? ಎ ಕುದುರೆ, ಬಿ ಜಿಂಕೆ, ಸಿ ಆನೆ, ಡಿ ಹುಲಿ. ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿಯುತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರನ್ನು ನಾಳಿನ ವಿಡಿಯೋದಲ್ಲಿ ಹೇಳ್ತೇನೆ. ಬನ್ನಿ, ಈಗ ಈ ಶಕ್ತಿಶಾಲಿ ಕುಬೇರ ಮಂತ್ರವನ್ನು 108 ಬಾರಿ ಭಕ್ತಿಯಿಂದ ಕೇಳುವ. ಅದಕ್ಕಿಂತ ಮುಂಚೆ ಓಂ ಶ್ರೀ ಕುಬೇರಾಯ ನಮಃ ಎಂದು ಕಮೆಂಟ್ ಮಾಡಿ. ಚಾನಲಿಗೆ ಹೊಸಬ್ರಾಗಿದ್ರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ, ಹತ್ರ ಇರುವ ಬೆಲ್ ಬಟನ್ ಪ್ರೆಸ್ ಮಾಡಿ, ಆಲ್ ಅನ್ನುವ ಆಪ್ಷನ್ ಅನ್ನು ಸೆಲೆಕ್ಟ್ ಮಾಡಿ. ನೀವು ಆನ್ಲೈನಿಂದ ಪೂಜೆಗೆ ಗಂಟೆಯನ್ನು ಖರೀದಿಸಲು ಇಚ್ಛಿಸಿದರೆ, ಈ ವಿಡಿಯೋದಲ್ಲಿ ಟ್ಯಾಗ್ ಮಾಡಿದ ಗಂಟೆಯನ್ನು ಖರೀದಿಸಬಹುದು. ಉದಾರ ಬುದ್ಧಿರುದ್ಧಾಮ ವೈಭವೋ ನರವಾಹನಃ ಕಿನ್ನರೇಶೋ ವೈಶ್ರವಣಃ ಕಾಲಚಕ್ರ ಪ್ರವರ್ತಕಃ. ಶ್ರೀ ಕೃಷ್ಣ ಜ್ಯೋತಿಷ್ಯಾಲಯ, ಉಡುಪಿಯ ಪ್ರಖ್ಯಾತ ಜ್ಯೋತಿಷ್ಯ ವಿದ್ವಾಂಸರು ದೈವಜ್ಞ ಶ್ರೀ ವಿದ್ಯಾತೀರ್ಥ ಪ್ರಸನ್ನ ಭಟ್. ನಿಮ್ಮ ಸಮಸ್ಯೆ ಯಾವುದೇ ಇದ್ದರೂ ತುಳುನಾಡಿನ ದೈವಾರಾಧನೆಯಿಂದ ಹಾಗೂ ಶ್ರೀಕೃಷ್ಣ ದೈವಿಕ ಶಕ್ತಿಯಿಂದ ಶಾಶ್ವತ ಪರಿಹಾರ ಮಾಡಿಕೊಡುತ್ತಾರೆ. ಉದಾರ ಬುದ್ಧಿರುದ್ಧಾಮ ವೈಭವೋ ನರವಾಹನಃ ಕಿನ್ನರೇಶೋ ವೈಶ್ರವಣಃ ಕಾಲಚಕ್ರ ಪ್ರವರ್ತಕಃ ಅಷ್ಟಲಕ್ಷ್ಮ್ಯಾ ಸಮಾಯುಕ್ತಃ ಅವ್ಯಕ್ತೋ ಅಮಲ ವಿಗ್ರಹಃ. ಉದಾರ ಬುದ್ಧಿರುದ್ಧಾಮ ವೈಭವೋ ನರವಾಹನಃ किन्नरेशो वैश्रवणः कालचक्रप्रवर्तकः अष्टलक्ष्म्या समायुक्तः अव्यक्तो अमलविग्रहः। उदारबुद्धिरुद्धाम वैभवो नरवाहनः किन्नरेशो वैश्रवणः कालचक्रप्रवर्तकः अष्टलक्ष्म्या समायुक्तः अव्यक्तो अमलविग्रहः। उदारबुद्धिरुद्धाम वैभवो नरवाहनः किन्नरेशो वैश्रवणः कालचक्रप्रवर्तकः अष्टलक्ष्म्या समायुक्तः अव्यक्तो अमलविग्रहः। उदारबुद्धिरुद्धाम वैभवो नरवाहनः किन्नरेशो वैश्रवणः कालचक्रप्रवर्तकः अष्टलक्ष्म्या समायुक्तः अव्यक्तो अमलविग्रहः। उदारबुद्धिरुद्धाम वैभवो नरवाहनः। किन्नरेशो वैश्रवणः कालचक्रप्रवर्तकः। अष्टलक्ष्म्या समायुक्तः अव्यक्तोऽमलविग्रहः। उदारबुद्धिरुद्धाम वैभवो नरवाहनः। किन्नरेशो वैश्रवणः कालचक्रप्रवर्तकः। अष्टलक्ष्म्या समायुक्तः अव्यक्तोऽमलविग्रहः। उदारबुद्धिरुद्धाम वैभवो नरवाहनः। किन्नरेशो वैश्रवणः कालचक्रप्रवर्तकः। अष्टलक्ष्म्या समायुक्तः अव्यक्तोऽमलविग्रहः। उदारबुद्धिरुद्धाम वैभवो नरवाहनः। किन्नरेशो वैश्रवणः कालचक्रप्रवर्तकः। अष्टलक्ष्म्या समायुक्तः अव्यक्तोऽमलविग्रहः। उदारबुद्धिरुद्धाम वैभवो नरवाहनः। किन्नरेशो वैश्रवणः कालचक्रप्रवर्तकः। अष्टलक्ष्म्या समायुक्तः अव्यक्तोऽमलविग्रहः। उदारबुद्धिरुद्धाम वैभवो नरवाहनः। किन्नरेशो वैश्रवणः कालचक्रप्रवर्तकः। अष्टलक्ष्म्या समायुक्तः अव्यक्तोऽमलविग्रहः। उदारबुद्धिरुद्धाम वैभवो नरवाहनः। किन्नरेशो वैश्रवणः कालचक्रप्रवर्तकः। अष्टलक्ष्म्या समायुक्तः अव्यक्तोऽमलविग्रहः। उदारबुद्धिरुद्धाम वैभवो नरवाहनः। किन्नरेशो वैश्रवणः कालचक्रप्रवर्तकः। अष्टलक्ष्म्या समायुक्तः अव्यक्तोऽमलविग्रहः। उदारबुद्धिरुद्धाम वैभवो नरवाहनः। किन्नरेशो वैश्रवणः कालचक्रप्रवर्तकः। अष्टलक्ष्म्या समायुक्तः अव्यक्तोऽमलविग्रहः। उदारबुद्धिरुद्धाम वैभवो नरवाहनः। किन्नरेशो वैश्रवणः कालचक्रप्रवर्तकः। अष्टलक्ष्म्या समायुक्तः अव्यक्तोऽमलविग्रहः। उदारबुद्धिरुद्धाम वैभवो नरवाहनः। किन्नरेशो वैश्रवणः कालचक्रप्रवर्तकः। अष्टलक्ष्म्या समायुक्तः अव्यक्तोऽमलविग्रहः। उदारबुद्धिरुद्धाम वैभवो नरवाहनः। किन्नरेशो वैश्रवणः कालचक्रप्रवर्तकः। अष्टलक्ष्म्या समायुक्तः अव्यक्तोऽमलविग्रहः। उदारबुद्धिरुद्धाम वैभवो नरवाहनः। किन्नरेशो वैश्रवणः कालचक्रप्रवर्तकः। अष्टलक्ष्म्या समायुक्तः अव्यक्तोऽमलविग्रहः। उदारबुद्धिरुद्धाम वैभवो नरवाहनः। किन्नरेशो वैश्रवणः कालचक्रप्रवर्तकः। अष्टलक्ष्म्या समायुक्तः अव्यक्तोऽमलविग्रहः। उदारबुद्धिरुद्धाम वैभवो नरवाहनः। किन्नरेशो वैश्रवणः कालचक्रप्रवर्तकः। अष्टलक्ष्म्या समायुक्तः अव्यक्तोऽमलविग्रहः। उदारबुद्धिरुद्धाम वैभवो नरवाहनः। किन्नरेशो वैश्रवणः कालचक्रप्रवर्तकः। अष्टलक्ष्म्या समायुक्तः अव्यक्तोऽमलविग्रहः। उदारबुद्धिरुद्धाम वैभवो नरवाहनः। किन्नरेशो वैश्रवणः कालचक्रप्रवर्तकः। अष्टलक्ष्म्या समायुक्तः अव्यक्तोऽमलविग्रहः। उदारबुद्धिरुद्धाम वैभवो नरवाहनः। किन्नरेशो वैश्रवणः कालचक्रप्रवर्तकः। अष्टलक्ष्म्या समायुक्तः अव्यक्तोऽमलविग्रहः। उदारबुद्धिरुद्धाम वैभवो नरवाहनः। किन्नरेशो वैश्रवणः कालचक्रप्रवर्तकः। अष्टलक्ष्म्या समायुक्तः अव्यक्तोऽमलविग्रहः। उदारबुद्धिरुद्धाम वैभवो नरवाहनः। किन्नरेशो वैश्रवणः कालचक्रप्रवर्तकः। अष्टलक्ष्म्या समायुक्तः अव्यक्तोऽमलविग्रहः। उदारबुद्धिरुद्धाम वैभवो नरवाहनः। किन्नरेशो वैश्रवणः कालचक्रप्रवर्तकः। अष्टलक्ष्म्या समायुक्तः अव्यक्तोऽमलविग्रहः। उदारबुद्धिरुद्धाम वैभवो नरवाहनः। किन्नरेशो वैश्रवणः कालचक्रप्रवर्तकः। अष्टलक्ष्म्या समायुक्तः अव्यक्तोऽमलविग्रहः। उदारबुद्धिरुद्धाम वैभवो नरवाहनः। किन्नरेशो वैश्रवणः कालचक्रप्रवर्तकः। अष्टलक्ष्म्या समायुक्तः अव्यक्तोऽमलविग्रहः। उदारबुद्धिरुद्धाम वैभवो नरवाहनः। किन्नरेशो वैश्रवणः कालचक्रप्रवर्तकः। अष्टलक्ष्म्या समायुक्तः अव्यक्तोऽमलविग्रहः। उदारबुद्धिरुद्धाम वैभवो नरवाहनः। किन्नरेशो वैश्रवणः कालचक्रप्रवर्तकः। अष्टलक्ष्म्या समायुक्तः अव्यक्तोऽमलविग्रहः। उदारबुद्धिरुद्धाम वैभवो नरवाहनः। किन्नरेशो वैश्रवणः कालचक्रप्रवर्तकः। अष्टलक्ष्म्या समायुक्तः अव्यक्तोऽमलविग्रहः। उदारबुद्धिरुद्धाम वैभवो नरवाहनः। किन्नरेशो वैश्रवणः कालचक्रप्रवर्तकः। अष्टलक्ष्म्या समायुक्तः अव्यक्तोऽमलविग्रहः। उदारबुद्धिरुद्धाम वैभवो नरवाहनः। किन्नरेशो वैश्रवणः कालचक्रप्रवर्तकः। अष्टलक्ष्म्या समायुक्तः अव्यक्तोऽमलविग्रहः। उदारबुद्धिरुद्धाम वैभवो नरवाहनः। किन्नरेशो वैश्रवणः कालचक्रप्रवर्तकः अष्टलक्ष्म्या समायुक्तः अव्यक्तो अमलविग्रहः उदारबुद्धिरुद्धाम वैभवो नरवाहनः किन्नरेशो वैश्रवणः कालचक्रप्रवर्तकः अष्टलक्ष्म्या समायुक्तः अव्यक्तो अमलविग्रहः उदारबुद्धिरुद्धाम वैभवो नरवाहनः किन्नरेशो वैश्रवणः कालचक्रप्रवर्तकः अष्टलक्ष्म्या समायुक्तः अव्यक्तो अमलविग्रहः उदारबुद्धिरुद्धाम वैभवो नरवाहनः किन्नरेशो वैश्रवणः कालचक्रप्रवर्तकः अष्टलक्ष्म्या समायुक्तः अव्यक्तो अमलविग्रहः उदारबुद्धिरुद्धाम वैभवो नरवाहनः किन्नरेशो वैश्रवणः कालचक्रप्रवर्तकः अष्टलक्ष्म्या समायुक्तः अव्यक्तो अमलविग्रहः उदारबुद्धिरुद्धाम वैभवो नरवाहनः किन्नरेशो वैश्रवणः कालचक्रप्रवर्तकः अष्टलक्ष्म्या समायुक्तः अव्यक्तो अमलविग्रहः उदारबुद्धिरुद्धाम वैभवो नरवाहनः किन्नरेशो वैश्रवणः कालचक्रप्रवर्तकः अष्टलक्ष्म्या समायुक्तः अव्यक्तो अमलविग्रहः उदारबुद्धिरुद्धाम वैभवो नरवाहनः किन्नरेशो वैश्रवणः कालचक्रप्रवर्तकः अष्टलक्ष्म्या समायुक्तः अव्यक्तो अमलविग्रहः उदारबुद्धिरुद्धाम वैभवो नरवाहनः किन्नरेशो वैश्रवणः कालचक्रप्रवर्तकः अष्टलक्ष्म्या समायुक्तः अव्यक्तो अमलविग्रहः उदारबुद्धिरुद्धाम वैभवो नरवाहनः किन्नरेशो वैश्रवणः कालचक्रप्रवर्तकः अष्टलक्ष्म्या समायुक्तः अव्यक्तो अमलविग्रहः उदारबुद्धिरुद्धाम वैभवो नरवाहनः किन्नरेशो वैश्रवणः कालचक्रप्रवर्तकः अष्टलक्ष्म्या समायुक्तः अव्यक्तो अमलविग्रहः उदारबुद्धिरुद्धाम वैभवो नरवाहनः किन्नरेशो वैश्रवणः कालचक्रप्रवर्तकः अष्टलक्ष्म्या समायुक्तः अव्यक्तो अमलविग्रहः उदारबुद्धिरुद्धाम वैभवो नरवाहनः किन्नरेशो वैश्रवणः कालचक्रप्रवर्तकः अष्टलक्ष्म्या समायुक्तः अव्यक्तो अमलविग्रहः उदारबुद्धिरुद्धाम वैभवो नरवाहनः किन्नरेशो वैश्रवणः कालचक्रप्रवर्तकः अष्टलक्ष्म्या समायुक्तः अव्यक्तो अमलविग्रहः उदारबुद्धिरुद्धाम वैभवो नरवाहनः। किन्नरेशो वैश्रवणः कालचक्रप्रवर्तकः। अष्टलक्ष्म्या समायुक्तः अव्यक्तो अमलविग्रहः। उदारबुद्धिरुद्धाम वैभवो नरवाहनः। किन्नरेशो वैश्रवणः कालचक्रप्रवर्तकः। अष्टलक्ष्म्या समायुक्तः अव्यक्तो अमलविग्रहः। उदारबुद्धिरुद्धाम वैभवो नरवाहनः। किन्नरेशो वैश्रवणः कालचक्रप्रवर्तकः। अष्टलक्ष्म्या समायुक्तः अव्यक्तो अमलविग्रहः। उदारबुद्धिरुद्धाम वैभवो नरवाहनः। किन्नरेशो वैश्रवणः कालचक्रप्रवर्तकः। अष्टलक्ष्म्या समायुक्तः अव्यक्तो अमलविग्रहः। उदारबुद्धिरुद्धाम वैभवो नरवाहनः। किन्नरेशो वैश्रवणः कालचक्रप्रवर्तकः। अष्टलक्ष्म्या समायुक्तः अव्यक्तो अमलविग्रहः। उदारबुद्धिरुद्धाम वैभवो नरवाहनः। किन्नरेशो वैश्रवणः कालचक्रप्रवर्तकः। अष्टलक्ष्म्या समायुक्तः अव्यक्तो अमलविग्रहः। उदारबुद्धिरुद्धाम वैभवो नरवाहनः। किन्नरेशो वैश्रवणः कालचक्रप्रवर्तकः। अष्टलक्ष्म्या समायुक्तः अव्यक्तो अमलविग्रहः। उदारबुद्धिरुद्धाम वैभवो नरवाहनः। किन्नरेशो वैश्रवणः कालचक्रप्रवर्तकः। अष्टलक्ष्म्या समायुक्तः अव्यक्तो अमलविग्रहः। उदारबुद्धिरुद्धाम वैभवो नरवाहनः। किन्नरेशो वैश्रवणः कालचक्रप्रवर्तकः। अष्टलक्ष्म्या समायुक्तः अव्यक्तो अमलविग्रहः। उदारबुद्धिरुद्धाम वैभवो नरवाहनः। किन्नरेशो वैश्रवणः कालचक्रप्रवर्तकः। अष्टलक्ष्म्या समायुक्तः अव्यक्तो अमलविग्रहः। उदारबुद्धिरुद्धाम वैभवो नरवाहनः। किन्नरेशो वैश्रवणः कालचक्रप्रवर्तकः। अष्टलक्ष्म्या समायुक्तः अव्यक्तो अमलविग्रहः। उदारबुद्धिरुद्धाम वैभवो नरवाहनः। किन्नरेशो वैश्रवणः कालचक्रप्रवर्तकः। अष्टलक्ष्म्या समायुक्तः अव्यक्तो अमलविग्रहः। उदारबुद्धिरुद्धाम वैभवो नरवाहनः। किन्नरेशो वैश्रवणः कालचक्रप्रवर्तकः। अष्टलक्ष्म्या समायुक्तः अव्यक्तो अमलविग्रहः। उदारबुद्धिरुद्धाम वैभवो नरवाहनः। किन्नरेशो वैश्रवणः कालचक्रप्रवर्तकः। अष्टलक्ष्म्या समायुक्तः अव्यक्तो अमलविग्रहः। उदारबुद्धिरुद्धाम वैभवो नरवाहनः। किन्नरेशो वैश्रवणः कालचक्रप्रवर्तकः। अष्टलक्ष्म्या समायुक्तः अव्यक्तो अमलविग्रहः। उदारबुद्धिरुद्धाम वैभवो नरवाहनः। किन्नरेशो वैश्रवणः कालचक्रप्रवर्तकः। अष्टलक्ष्म्या समायुक्तः अव्यक्तो अमलविग्रहः। उदारबुद्धिरुद्धाम वैभवो नरवाहनः। किन्नरेशो वैश्रवणः कालचक्रप्रवर्तकः। अष्टलक्ष्म्या समायुक्तः अव्यक्तो अमलविग्रहः। उदारबुद्धिरुद्धाम वैभवो नरवाहनः। किन्नरेशो वैश्रवणः कालचक्रप्रवर्तकः। अष्टलक्ष्म्या समायुक्तः अव्यक्तो अमलविग्रहः। उदारबुद्धिरुद्धाम वैभवो नरवाहनः। किन्नरेशो वैश्रवणः कालचक्रप्रवर्तकः। अष्टलक्ष्म्या समायुक्तः अव्यक्तो अमलविग्रहः। उदारबुद्धिरुद्धाम वैभवो नरवाहनः। किन्नरेशो वैश्रवणः कालचक्रप्रवर्तकः। अष्टलक्ष्म्या समायुक्तः अव्यक्तो अमलविग्रहः। उदारबुद्धिरुद्धाम वैभवो नरवाहनः। किन्नरेशो वैश्रवणः कालचक्रप्रवर्तकः। अष्टलक्ष्म्या समायुक्तः अव्यक्तो अमलविग्रहः। उदारबुद्धिरुद्धाम वैभवो नरवाहनः। किन्नरेशो वैश्रवणः कालचक्रप्रवर्तकः। अष्टलक्ष्म्या समायुक्तः अव्यक्तो अमलविग्रहः। उदारबुद्धिरुद्धाम वैभवो नरवाहनः। किन्नरेशो वैश्रवणः कालचक्रप्रवर्तकः। अष्टलक्ष्म्या समायुक्तः अव्यक्तो अमलविग्रहः। उदारबुद्धिरुद्धाम वैभवो नरवाहनः। किन्नरेशो वैश्रवणः कालचक्रप्रवर्तकः। अष्टलक्ष्म्या समायुक्तः अव्यक्तो अमलविग्रहः। उदारबुद्धिरुद्धाम वैभवो नरवाहनः। किन्नरेशो वैश्रवणः कालचक्रप्रवर्तकः। अष्टलक्ष्म्या समायुक्तः अव्यक्तो अमलविग्रहः। उदारबुद्धिरुद्धाम वैभवो नरवाहनः। किन्नरेशो वैश्रवणः कालचक्रप्रवर्तकः। अष्टलक्ष्म्या समायुक्तः अव्यक्तो अमलविग्रहः। उदारबुद्धिरुद्धाम वैभवो नरवाहनः। किन्नरेशो वैश्रवणः कालचक्रप्रवर्तकः। अष्टलक्ष्म्या समायुक्तः अव्यक्तो अमलविग्रहः। उदारबुद्धिरुद्धाम वैभवो नरवाहनः। किन्नरेशो वैश्रवणः कालचक्रप्रवर्तकः। अष्टलक्ष्म्या समायुक्तः अव्यक्तो अमलविग्रहः। उदारबुद्धिरुद्धाम वैभवो नरवाहनः। किन्नरेशो वैश्रवणः कालचक्रप्रवर्तकः। अष्टलक्ष्म्या समायुक्तः अव्यक्तो अमलविग्रहः। उदारबुद्धिरुद्धाम वैभवो नरवाहनः। किन्नरेशो वैश्रवणः कालचक्रप्रवर्तकः। अष्टलक्ष्म्या समायुक्तः अव्यक्तो अमलविग्रहः। उदारबुद्धिरुद्धाम वैभवो नरवाहनः। किन्नरेशो वैश्रवणः कालचक्रप्रवर्तकः। अष्टलक्ष्म्या समायुक्तः अव्यक्तो अमलविग्रहः। उदारबुद्धिरुद्धाम वैभवो नरवाहनः। किन्नरेशो वैश्रवणः कालचक्रप्रवर्तकः। अष्टलक्ष्म्या समायुक्तः अव्यक्तो अमलविग्रहः। उदारबुद्धिरुद्धाम वैभवो नरवाहनः। किन्नरेशो वैश्रवणः कालचक्रप्रवर्तकः। अष्टलक्ष्म्या समायुक्तः अव्यक्तो अमलविग्रहः। उदारबुद्धिरुद्धाम वैभवो नरवाहनः। किन्नरेशो वैश्रवणः कालचक्रप्रवर्तकः। अष्टलक्ष्म्या समायुक्तः अव्यक्तो अमलविग्रहः। उदारबुद्धिरुद्धाम वैभवो नरवाहनः। किन्नरेशो वैश्रवणः कालचक्रप्रवर्तकः। अष्टलक्ष्म्या समायुक्तः अव्यक्तो अमलविग्रहः। उदारबुद्धिरुद्धाम वैभवो नरवाहनः। किन्नरेशो वैश्रवणः कालचक्रप्रवर्तकः। अष्टलक्ष्म्या समायुक्तः अव्यक्तो अमलविग्रहः। उदारबुद्धिरुद्धाम वैभवो नरवाहनः। किन्नरेशो वैश्रवणः कालचक्रप्रवर्तकः। अष्टलक्ष्म्या समायुक्तः अव्यक्तो अमलविग्रहः। उदारबुद्धिरुद्धाम वैभवो नरवाहनः। किन्नरेशो वैश्रवणः कालचक्रप्रवर्तकः। अष्टलक्ष्म्या समायुक्तः अव्यक्तो अमलविग्रहः। उदारबुद्धिरुद्धाम वैभवो नरवाहनः। किन्नरेशो वैश्रवणः कालचक्रप्रवर्तकः। अष्टलक्ष्म्या समायुक्तः अव्यक्तो अमलविग्रहः। उदारबुद्धिरुद्धाम वैभवो नरवाहनः। किन्नरेशो वैश्रवणः कालचक्रप्रवर्तकः। अष्टलक्ष्म्या समायुक्तः अव्यक्तो अमलविग्रहः। उदारबुद्धिरुद्धाम वैभवो नरवाहनः। किन्नरेशो वैश्रवणः कालचक्रप्रवर्तकः। अष्टलक्ष्म्या समायुक्तः अव्यक्तो अमलविग्रहः। उदारबुद्धिरुद्धाम वैभवो नरवाहनः। किन्नरेशो वैश्रवणः कालचक्रप्रवर्तकः। अष्टलक्ष्म्या समायुक्तः अव्यक्तो अमलविग्रहः। उदारबुद्धिरुद्धाम वैभवो नरवाहनः। किन्नरेशो वैश्रवणः कालचक्रप्रवर्तकः। अष्टलक्ष्म्या समायुक्तः अव्यक्तो अमलविग्रहः। उदारबुद्धिरुद्धाम वैभवो नरवाहनः। किन्नरेशो वैश्रवणः कालचक्रप्रवर्तकः। अष्टलक्ष्म्या समायुक्तः अव्यक्तो अमलविग्रहः। उदारबुद्धिरुद्धाम वैभवो नरवाहनः। किन्नरेशो वैश्रवणः कालचक्रप्रवर्तकः। अष्टलक्ष्म्या समायुक्तः अव्यक्तो अमलविग्रहः। उदारबुद्धिरुद्धाम वैभवो नरवाहनः। किन्नरेशो वैश्रवणः कालचक्रप्रवर्तकः। अष्टलक्ष्म्या समायुक्तः अव्यक्तो अमलविग्रहः। उदारबुद्धिरुद्धाम वैभवो नरवाहनः। किन्नरेशो वैश्रवणः कालचक्रप्रवर्तकः। अष्टलक्ष्म्या समायुक्तः अव्यक्तो अमलविग्रहः। उदारबुद्धिरुद्धाम वैभवो नरवाहनः। किन्नरेशो वैश्रवणः कालचक्रप्रवर्तकः। अष्टलक्ष्म्या समायुक्तः अव्यक्तो अमलविग्रहः। उदारबुद्धिरुद्धाम वैभवो नरवाहनः। किन्नरेशो वैश्रवणः कालचक्रप्रवर्तकः। अष्टलक्ष्म्या समायुक्तः अव्यक्तो अमलविग्रहः। उदारबुद्धिरुद्धाम वैभवो नरवाहनः। किन्नरेशो वैश्रवणः कालचक्रप्रवर्तकः। अष्टलक्ष्म्या समायुक्तः अव्यक्तो अमलविग्रहः। उदारबुद्धिरुद्धाम वैभवो नरवाहनः। किन्नरेशो वैश्रवणः कालचक्रप्रवर्तकः। अष्टलक्ष्म्या समायुक्तः अव्यक्तो अमलविग्रहः। उदारबुद्धिरुद्धाम वैभवो नरवाहनः। किन्नरेशो वैश्रवणः कालचक्रप्रवर्तकः। अष्टलक्ष्म्या समायुक्तः अव्यक्तो अमलविग्रहः। उदारबुद्धिरुद्धाम वैभवो नरवाहनः। किन्नरेशो वैश्रवणः कालचक्रप्रवर्तकः। अष्टलक्ष्म्या समायुक्तः अव्यक्तो अमलविग्रहः। उदारबुद्धिरुद्धाम वैभवो नरवाहनः। किन्नरेशो वैश्रवणः कालचक्रप्रवर्तकः। अष्टलक्ष्म्या समायुक्तः अव्यक्तो अमलविग्रहः। उदारबुद्धिरुद्धाम वैभवो नरवाहनः। किन्नरेशो वैश्रवणः कालचक्रप्रवर्तकः। अष्टलक्ष्म्या समायुक्तः अव्यक्तो अमलविग्रहः। उदारबुद्धिरुद्धाम वैभवो नरवाहनः। किन्नरेशो वैश्रवणः कालचक्रप्रवर्तकः। अष्टलक्ष्म्या समायुक्तः अव्यक्तो अमलविग्रहः। उदारबुद्धिरुद्धाम वैभवो नरवाहनः किन्नरेशो वैश्रवणः कालचक्रप्रवर्तकः अष्टलक्ष्म्या समायुक्तः अव्यक्तो अमलविग्रहः। उदारबुद्धिरुद्धाम वैभवो नरवाहनः किन्नरेशो वैश्रवणः कालचक्रप्रवर्तकः अष्टलक्ष्म्या समायुक्तः अव्यक्तो अमलविग्रहः। उदारबुद्धिरुद्धाम वैभवो नरवाहनः किन्नरेशो वैश्रवणः कालचक्रप्रवर्तकः अष्टलक्ष्म्या समायुक्तः अव्यक्तो अमलविग्रहः। उदारबुद्धिरुद्धाम वैभवो नरवाहनः किन्नरेशो वैश्रवणः कालचक्रप्रवर्तकः अष्टलक्ष्म्या समायुक्तः अव्यक्तो अमलविग्रहः।